पूर्व कर्मधारे जाति देशी। पूर्व कर्मधारे कर्मधारे समासे जातीय प्रत्यय परता देशीय परता पूर्व भवति। भाषित पुंस्कादनु विस्त्रिया पूर्व भवति। प्रतिषेधार्थोऽयम् आरम्भः। प्रतिषेधार्थ शब्द से अयमपि अर्थो भवति प्रतिषेध करणाय प्रतिषेधयितुं प्रतिषेधं विधातुम् आरभ्यते। परम प्रतिषेधार्थ अर्थ शब्दों निवृत्तिवाचक मस्कार्थो धूमा मशक निवृत्त्यर्थ धूमा तथा प्रतिषेध निवृत्त्यर्थ इदम् अयम् आरम्भ। प्रतिषेधार्थ प्रतिषेधम अपसारयितुं प्रतिषेधम अर्थ शब्दात् निवृत्तिवाचको अस्ति। प्रतिषेध निवृत्त्यर्थोऽयम् आरम्भः इति अर्थो भविष्यति। तर्हि कर्मधारे समासे जातीय न को विधाय इत्युक्तं तत्रापि भवति। पाचक वृन्दारिका पाचिका वृन्दारिका पाचक वृन्दारिका अत्र पाचक शब्दों ककारोब्ध अस्ति तर्हि कर्मधारे समासत्वात् तत्र भवति। यथा तत्र निषेधः आसीत् कोपधाय इति ककारोब्धाय मद्रिका भार्या यस्य कारिका भार्या यस्य पाचिका भार्या यस्य पाचिका भार्या शब्दो भवति। पाचक भार्या न भवति। पाचिका भार्या पाचक भार्या तदा तु भवति पर भार्या शब्द आकारान्तो भवति। पाचक पाचिका भार्या पाचक भार्या परम पाचिका भार्या यस्य इति यदि ब्रूमः तदा पाचक भार्या इति न भवति। पाचिका भार्या भार्या शब्द सरसो भविष्यति गो स्त्रियोर उपसर्जनस्य। पाचिका भार्या यस्य शब्दद्वयम् अत्र अवलोकयितुं शक्यते। शब्दद्वयं शक्यते आलोचयितुम् अवलोकयितुं। यथा पाचक भार्या इति एकः शब्दः। पाचिका भार्यः इति अपरः शब्दः। अत्र ह्रस्व अस्ति। पाचिका भार्यः पाचिका भार्या यस्य इति अस्ति चेत् पाचिका भार्या इति भवति। पाचिका भार्यः परं यदि कर्मधारय समासः क्रियते तदा पाचक भार्या इति। पाचिका भार्या न भवति।
पाचक भार्या इति भवति। अस्मिन् पुंवत्कर्म धारयति सूत्रेण पाचक भार्या। पाचिका चासो भार्या, पाचक भार्या। पाचिका भी है और वही भार्या भी। पाचक वृंदारिका, पाचक जातिया, पाचक देशिया। पाचक वृंदारिका। संज्ञा पूर्ण्योस्थित्युक्तम् तत्रापि भवति पुंवद्भाव। दत्त वृंदारिका, दत्त जातीय, दत्त देशीय। पूर्ण्य पंचम वृंदारिका, पंचम जातीय, पंचम देशीय। पूर्णी प्रत्यांता पंचमी शब्द से पंचम शब्द हो जाता पुंवद्भावेन। वृद्धि निमित्तस्य तद्धितस्य रक्त विकारे इत्युक्तम् तत्रापि भवति श्रोघ्न वृंदारिका, श्रोघ्न जातीय, श्रोघ्न देशीय। श्रोघ्न अच्छा सुंदर। पाचक वृंदारिका का मतलब है सुंदर पाचिका, अच्छी पाचिका। वृंदारक शब्द वृंदारक नाग कुंजरई पूज्यमानम। तत्र द्वितीय अध्याये प्रथमे पादे सूत्रमस्ति वृंदारक नाग कुंजर त्रयोपि शब्दाः पूजावचना सन्ति। पूजां विदधति एते शब्दाः। तत् वृंदारक नाग कुंजरई पूज्यमानम। पूज्यमान वाची अस्ति गोवृंदारकः। यथा पूज्यमान वाची शब्द प्रथमान्त अस्ति तत्र समासे पूर्व प्रयोगो भवति। समास प्रकरणे यत्र सूत्रेषु प्रथमा विभक्तिरस्ति तस्य उपसर्जन संज्ञा जायते इति कृत्वा उपसर्जनं पूर्वं पूर्व प्रयोगार्थं तत्र उपसर्जन संज्ञा क्रियते। तर्हि वृंदारक नाग कुंजर शब्दाः अन्ते गच्छन्ति, उत्तरपदे गच्छन्ति। यतोहि तृतीयान्ता शब्दाः सन्ति। वृंदारक तथैव पाचक वृंदारिका इति। वृंदारिका शब्द एवं तु व्यवहारे विशेषणस्य पूर्वः प्रयोगो श्रूयते, परमत्र तु विशेषणम् अस्ति वृंदारकः, पर प्रयोगः भविष्यति। एवमेव भाषायां प्रयोगो भवति। वृंदारक पाचिका एवं न उच्यते, पाचक वृंदारिका इति उच्यते। यदि विशेषण पूर्व प्रयोग स्यात् वृंदारक पाचिका इति प्रयोगः भवेत्। वृंदारक पाचिका इति प्रयोग न भवति। पाचक वृंदारिका, पाचक जातीय, पाचक देशीय। पंचम वृंदारिका, पंचम जातीय। वृद्धि निमित्तस्य च तद्धितस्य रक्त विकारे इत्युक्तम्। वृद्धेर निमित्तं यस्मिन् तद्धिते। वृद्धेर निमित्तं किं भवति? यकारः णकारः ककारवात् अचोणिति यदि अनुवर्तते तद्धितेषु चामादे इति सूत्रे तर्हि इत् णित् कित् इति प्रत्ययः इत् प्रत्यय णित् प्रत्यय कित् प्रत्यय वृद्धेर निमित्तं भवन्ति। तर्हि अत्र वृद्धि निमित्तस्य तद्धितस्य रक्त विकारे रक्तम अर्थम विकारम अर्थम च त्यक्त्वा स्वांगात् चेतो अमानिनी इत्युक्तं तत्रापि भवति श्लक्षण मुख वृंदारिका, श्लक्षण मुख जातीय, श्लक्षण मुख देशीय, श्लक्षण मुखी चासो वृंदारिका, श्लक्षण मुखी चासो वृंदारिका। स्वांगवाचिना परे ईकारो भवति चेत् तत्र पुंवद्भावो न भवति। यथा दीर्घकेशी भार्या, पुंवद्भाव न जाता। श्लक्षण मुखी चासो वृंदारिका, श्लक्षण मुख वृंदारिका। अत्र तो मुखी शब्द से मुख शब्द हो जाता।
लक्षण मुख वृंदारिका स्वांगात चेतो अमानी नीति सूत्र न कार्यम कृतवत लक्षण मुख जातीय लक्षण मुख देशीय जाते स्थित्युक्तम तत्रापि भवति कठ वृंदारिका कठ जातीय कठ देशीय भाषित पुंस्कादित्य भाषित पुंस्कादित्युक्तम खट्वा वृंदारिका भाषित पुंस्कादित्य खट्वा चासो वृंदारिका खट्वा वृंदारिका अनुंगित्य ब्रह्म बंधु वृंदारिका अनुंगित्ते ब्रह्म बंधु यदि ऊं विद्यते ब्रह्म बंधु तो लिंगात्मक शब्द है, वृंदारिका पंची शब्द है। ब्रह्म बंधुर्यस्या भाषित पुंस्कारित्य खट्वा वृंदारी खट्वा के समान क्या है खट्वा वृंदारी भाषित पुंसक नहीं है ये अभाषित पुंसक है ये खट्वा शब्द उमा पुंसी अस्य प्रयोगो न दृश्यते खट्व शब्द से समास तो कर्मधारय ही होगा। खट्वा चासो वृंदारिका परम अत्र खट्वा शब्द अभाषित पुंसक वर्तते न तो भाषित पुंसक ब्रह्मबंधु ऊं प्रत्यंत अस्ति अस्तु जातेश्चैति उक्तम तत्रापि भवति कठ वृंदारिका त्रिपुंत भाव जाता कठी वृंदारिका न भवति कुक्कुटादीनाम अंडादिषु पुंवद्भावो वक्तव्यः कुक्कुट्या अंडम कुक्कुटांडम मृग्यः पदम मृगपदम मृग्यः क्षीरम मृगक्षीरम काक्यः श्रादः नहीं शावः काकशावः अंडादिषु पुंवद् भाव वक्तव्य कुक्कुट्या अंडम कुक्कुटांडम अत्र पुंवद् भाव जाता मृग्यः पदम मृगपदम मृग्यः क्षीरम मृगक्षीरम भवति भाषायाम् एवं प्रयोगो दृश्यते मृग क्षीर मृगी क्षीर न उच्यते यद्यपि क्षीरम मृग्या एव भवति पुनरपि मृग क्षीरम इत्येव प्रयुज्यते मृग्या मृगी क्षीरम न उच्यते अस्य शब्दस्य प्रयोगः मृग क्षीरम इत्येवं रूपेण भवति तथा कुक्कुटांडम यद्यपि अंडम तो कुक्कुट्या एव भवति न तो कुक्कुटस्य पुनरपि प्रयोगस्तु कुक्कुटांडम इत्येव भवति न तो कुक्कुट्यांडम कुक्कुट्यंडम इति न भवति कुक्कुटी अंडम कुक्कुट्यंडम इति न भवति मृग्या पदम मृगी का पद मृग पदम इत्येव उच्यते यत् चिन्हम क्वचित् भवति न तो बोलते हैं अरे मृग का निशान है पैर है मृग पदम इति उच्यते न तो मृगी पदम पश्यामः काक्या साव अत्र साव माने बच्चा का कव्वे का बच्चा कवि कवि बच्चा तो उसका होता है कवि का काकी का न बोलकर काक का ही बोल देते हैं हिंदी भाषा में पूछे थे कवि का बच्चा नैवा स्त्री पूर्वपदस्य विवक्षितत्वात् अस्य पूर्ण भाव वक्तव्य इत्यस्य खंडनं क्रियते स्त्रीत्वेन विना पूर्वपदार्थो अत्र जाति सामान्येन विवक्षिता अस्त्री पूर्वपदस्य विवक्षित
कुक्कुटादिषु पूर्वपदार्थो जाति अस्ति स च सामान्य स्त्रीत्वादि विशेष रहितेन रूपेण विवक्षितः कुंद भावात् सप्तम खिद घादिकेषु भवति विप्रतिषेधेन कुंद भावो विप्राप्नोति ह्रस्वत्वं विप्राप्नोति घर उपकल चेलड खिद घादिषु घादिकेषु कः पाठः अस्ति घादिकेषु इति स्यात् तस्मिन् पुस्तके तत्र रेवली पुस्तके घादिकेषु खित् प्रत्यय यथा कालिं मन्या हरिणीं मन्या खित् प्रत्यय अस्ति ह्रस्वत्वं पूर्वं जातम् कुंद भाव न जाता पुनः हरिणीं मन्या घादि प्रत्यय था पट्वी तरह ह्रस्व हो जाता पट्वी रूपा रूप प्रत्यय पट्वी कल्पा पट्वी का क प्रत्यय अस्ति अत्र पट्वी का मृद्वी का सर्वत्रापि ह्रस्व हो जाता यह इडबिड दरत पृथु उषिज इत्येते जनपद शब्दा क्षत्रिय वचना तत्र तद्राज प्रत्यय स्त्रियाम अतश्च इति लुकी कृते इडबिड वृंदारिका इडबिड चासो वृंदारिका इडबिड वृंदारिका इडबिड वृंदारिका इति विग्रीय समासः क्रियते तत्र पुंद भावेन एडबिड आदय पुंद शब्दः क्रियन्ते पुंद भाव यदा भवति तदा तदा किं भवति तद्राज प्रत्ययस्य स्त्रियाम् अतश्च स्त्रियां लुक् भवति न तु पुंसि इडबिड शब्दस्य यदा पुंसि अतिदेशो भवति पुंवद अतिदेशो भवति तदा एडबिड इति आगमिष्यति यतोहि पुल्लिङ्गे तु अकार प्रत्ययस्य लुक् न भवति पुल्लिङ्गे लुक् न भवति स्त्रियां लुक् भवति पुंद भावेन एडबिड आदय पुंस शब्दः क्रियन्ते एडबिड वृंदारिका औषध वृंदारिका दारद वृंदारिका पार्थ वृंदारिका एव भवन्ति पृथु शब्द अस्ति इडबिड दरद पृथु उषिज जनपद शब्दा क्षत्रिय वचना सन्ति तत्र तद्राज प्रत्ययस्य स्त्रियाम् अतश्च इति लुकी कृते एडबिड वृंदारिका औषध वृंदारिका दारद वृंदारिका एवं भवन्ति घरूप कल्प चेलट भ्रुव गोत्र मत तेषु ज्ञोने का चोरस्व नाम अस्ति कस्यचित् क्षत्रियस्य सर्वे नामानि सन्ति सर्वाणि इमानि शब्दरूपाणि इडविड दरद पृथु उषिज एतत् लिखितं न जनपद शब्दा क्षत्रियवाचिनः जनपद शब्दापि सन्ति क्षत्रियवाचकापि सन्ति यथा पञ्चाल शब्दो जनपदवाचकोऽपि अस्ति क्षत्रियवाचकोऽपि अस्ति समान एव भवति क्वचित् एवं समान भवति अंगः देशवचनोऽपि अस्ति क्षत्रियवचनोऽपि अंगः भंगः तद्राज प्रत्ययस्य स्त्रियां लुक् भवति पुंसि अतिदेशः क्रियते चेत् लुक् न भविष्यति प्रत्ययस्य एडबिड औषिज दारद पार्थ इति पूर्वपदे दृश्यते गरु कल्प चेलड इत्यादिषु परतः भाषित पुंस्कात् परो यो ङी प्रत्यय तदन्तस्य अनेकाचो ह्रस्वो भवति कथम अर्थः क्रियते घरूप कल्प चेलट भ्रू गोत्र मत हत इत्येतेषु परतः ज्ञो ज्ञन्तस्य अनेकाचो ह्रस्वो भवति ज्ञन्तस्य ङी इति प्रत्ययग्रहणं तदन्तग्रहणं गतदिवसे मया उक्तं प्रत्ययग्रहणे तदन्तग्रहणं तर्हि ङी प्रत्ययो अस्ति ङी इत्यस्य ज्ञन्त्यस्य अनेकाच ह्रस्वो भवति भाषित पुंस्कात् परो यो ङी प्रत्यय
भाषित पुंस्कात् परो योगी प्रत्यय तदंत से नेकासो रसो होती। यथा ब्राह्मणी तरा, ब्राह्मण शब्दात् गी प्रत्ययो जाता ब्राह्मणी इति भाषित पुंसक शब्दो अस्ति ब्राह्मण। भाषिता पुमान् समानायम् आकृतो एकस्मिन् प्रवृत्ति निमित्ते। यथा मया विग्रह कृता तद तु तात्विकम् अस्ति, परं सामान्य रूपेण एवं विगृह्णन्ति। भाषिता पुमान् समानायम् आकृतो एकस्मिन् प्रवृत्ति निमित्ते स भाषित पुंसकः एवं विगृह्णन्ति। तात्विकं यदि विग्रह क्रियते तदा भाषिता पुमान् यस्मिन् अर्थे तद् भाषित पुंसकं भाषित पुंसकयो भाषित पुंसक प्रवृत्ति निमित्तम् आगच्छति। तद योगात् तत् प्रतिपादकः शब्दो विभाषित पुंसको भवति। भाषित पुंसक अर्थ योगात् शब्दो विभाषित पुंसकः, परम तस्य विग्रह प्रदर्शने तो भाषिता पुमान् यस्मिन् अर्थे नहीं भाषिता पुमान् समानायम् आकृतो एकस्मिन् प्रवृत्ति निमित्ते तद अध्यारित एवं विग्रह संपाद्यते। भाषिता पुमान् समानायम् आकृतो एकस्मिन् प्रवृत्ति निमित्ते। तर्हि अत्र यन्तस्य रसो भवति है। ब्राह्मणी तरा, ब्राह्मणी तमा, ब्राह्मणी रूपा, ब्राह्मणी कल्पा, चेलट ब्राह्मणी चेली। ब्राह्मणी ब्रुवा निंदावाचक सन्ति। चेली, ब्रुवा, गोत्रा, ब्राह्मणी मता, ब्राह्मणी हता। चेलादिना वृत्ति विषय कुछ वचनत्वात् तै कुत्सितानि कुत्सनैति समास। चेलट, ब्रुव और गोत्र ये तीन शब्द मेरे ख्याल में निंदावाचक है। त्रय शब्द निंदावाचक सन्ति। रूप कल्पा प्रत्याश चेलडादीनि उत्तरपदानि। ब्राह्मणी तरा, ब्राह्मणी तमा, ब्राह्मणी रूपा, ब्राह्मणी कल्पा। रूप प्रत्यय प्रशंसायां भवति, कल्प समाने भवति। ब्राह्मणी कल्पा ब्राह्मणी जैसी। गुरुकल्प, ऋषि कल्प ऋषि जैसे हैं। ऋषि कहने में किसी को आपत्ति आए तो फिर ऋषि कल्प कह देते हैं, क्योंकि ये ऋषि बता रहे हैं तो फिर कह देते हैं ऋषि कल्प। महर्षि दयानंदस्य परंपरायां ऋषि शब्दः मनुष्य जीवनस्य सर्वोत्कर्ष सर्वो सर्वोत्कर्षवान् भवति, सर्वोत्कर्ष युक्तः भवति।
परं प्राचीन परंपरायां ऋषि ऋषिभ्यो भी अग्रे देवा भवन्ति इति तत्र प्राप्यते। अतः ऊर्ध्वं देवा ऋषयः भवन्ति, अतः ऊर्ध्वं देवा। परं अत्र तु प्राचीनेषु दृश्यते आचार्यशब्दमपि उत्कर्षयुक्तम् एव वर्णयन्ति आचार्यशब्दं। परम् एकदा कश्चित् एवं व्याख्याति स्म कि शंकराचार्य महाभागम कोऽपि न कथयति, ऋषि शंकराचार्य आचार्य शंकराचार्य वदन्ति। अर्थात स अवमूल्यं करोति स्म, कर्तुमिच्छति स्म आचार्यस्य। तदा स कथयति स्म, देखो पश्यन्तु, कोऽपि न कथयति ऋषि शंकराचार्य, एवमेव कथयन्ति आचार्य शंकराचार्य। घैरुकल्पः प्रत्याह चेलडादीनि उत्तरपदानि ब्रवीतीति ब्रुव पचाद्यचि वच्यादेशो गुणस्य निपातनात् न भवति। तिङो गोत्रादीनि कुत्सनाभीक्षणेव तत्र अष्टमे अध्याये प्रथमे पादे सप्तविंशतितमं सूत्रमस्ति। तत्र ब्रू धातोः कनि कृत् प्रत्यये निपातनं वक्ष्यति। ज्ञेति किं दत्तातरा गुप्तातरात्र ज्ञन्तं नास्ति, आबन्तम् अस्ति। अनेका च इति किं नद्या शेषस्यान्यतरस्याम् इति वक्ष्यति। भाषित पुंस्कादित्येव आमलकीतरा कुवलीतरा। भाषित पुंस्कादित्येव आमलकीतरा कुवलीतरा है। भाषित पुंसको नास्ति न आमलकी शब्द, अभाषित पुंसक अस्ति आमलकी शब्द। ये तो ही प्रवृत्ति भेदो अस्ति। आमलकी शब्द वृक्षवाचको अस्ति, आमलकम फलवाचको भवति इति। समानाय आकृतो एकस्मिन् प्रवृत्ति निमित्ते यद् भाषित पुंसकं तदेव भवति। तदेव फलं किंचिद अस्ति, बेर वगैरह। कमल भवति, कमल कुवल कमल, कमल का पौधा। तरफ इति बहुत ही अच्छा प्रशंसा, एक प्रकार से कुवली जैसा होगा वो दूसरा, और ये कुवली तरह। कमल का पौधा, साक्षात कमल का पौधा। नद्या शेषस्यान्यतरस्याम्, शेष पदम उपयुक्ताद् अन्य शेषा इति अर्थे प्रयुज्यते। उपयुक्ताद् अन्यः शेषा इत्यर्थे प्रयुज्यते। तर्हि किं जातम् अत्र? अगीचया नदी यन्तं च यदेकाच् ब्रह्मबन्धुतरा। नद्या शेषस्य घादिषु परतः ह्रस्वो भवति अन्यतरस्याम्। कस्य शेष?
नद्यः नदी संज्ञकस्य शेषस्य उपयुक्ताद् अन्य शेषा घादिषु परता घर उपकल्पे ह्रस्व भवति नद्या शेषस्य अन्यतरस्यां ह्रस्व भवति कस्य शेष अगीच या नदी गन्तुं चेदेकाच् उपरिष्टात् उक्तम् अस्ति ग्यन्तस्य अनेकाच तर्हि तद् भिन्नं किं भवेत् गी भिन्नं स्यात् यदि ग्यन्तम् अस्ति चेत् एकाच् स्यात् यथा तत्र नीतिरस्वस्य पुनः शेषोघ्य सखी इति उच्यते तदा एवम् उच्यते किमुच्यते ह्रस्वमिकारान्तम् उकारान्तं यन्न स्त्रियाख्यं स्त्रियाख्यं च सत् यन्न नदी संज्ञकम् स्त्रियाख्य है तो जो नदी संज्ञक नहीं है तथैव अत्र शेषस्य अगीचया नदी गन्तुं च यदेकाच् ब्रह्मबन्धुतरा ब्रह्मबन्धुतमा वीरबन्धुतरा वीरबन्धुतरा स्त्रीतरा स्त्रीतरा स्त्रीतमा स्त्रीतमा अगीचया नदी गन्तुं च यदेकाच् ब्रह्मबन्धुतरा ब्रह्मबन्धुतमा वीरबन्धुतरा वीरबन्धुतरा स्त्रीतरा स्त्रीतमा कृतनद्याः प्रतिषेधो वक्तव्यः कृन्नद्याः नकारद्वयं जातम् कृन्नद्याः प्रतिषेधो वक्तव्यः कृन्नदी भवति न लक्ष्मी शब्दः अस्ति कृत् संज्ञको अस्ति नदी संज्ञकश्च अस्ति कृत् प्रत्ययो अस्ति अत्र ईकार प्रत्ययन्तो लक्ष्मी शब्दः कृत् नद्यन्तो भवति लक्ष्मीतरा इति प्रतिषेधो वक्तव्यः तेन ह्रस्वो न भवति अत्र स्त्री शब्दः एकाच अस्ति ङी प्रत्ययान्तः अस्ति परम् एकाच अस्ति इति विकल्पेन ह्रस्वो भवति स्त्रीतरा स्त्रीतमा अगीचया नदी यथा ब्रह्मबन्धु अस्ति गी प्रत्ययान्तः नास्ति न ब्रह्मबन्धु ऊङ् प्रत्ययान्तः अस्ति गी नास्ति तो अगीचया नदी गन्तुं चेदेव स्त्री शब्द गन्तुं च एकाच् अस्ति ब्रह्मबन्धुतरा ब्रह्मबन्धुतरा ह्रस्व विकल्पेन भवति वीरबन्धुतरा वीरबन्धुतरा उगितश्च उगितश्च परस्य नद्यः गादिषु अन्यतरस्यां ह्रस्वो भवति श्रेयसीतरा श्रेयसीतरा उगितश्च उगितः परो या नदी गादिषु परता विकल्पेन उगित किमस्ति ईयसुन् प्रत्ययो अस्ति न प्रशस्यस्य स्र ईयसुन् भवति तदि उगित उगित किं जातम् प्रशस्य शब्दस्य स्र इति जातम् ईयसुन् प्रत्यये उगित अस्ति न उगित गया है तो ईयस ते सूत्रेण टीलोवा प्राप्नोति प्रकृत्यैकाच् एकाच प्रकृति भाव भवति पुनः आत्मन श्रेयस उगितस्य नीप् इति भवति श्रेयसी इति जायते तर्हि श्रेयसीतरा श्रेयसी श्रेयस्तरा अन्यतरस्यां ह्रस्वो भवति एकदा ह्रस्वो एकदा ह्रस्वो भवति एकदा दीर्घो भवति एकदा पुंवद्भावोऽपि अत्र पक्षे भवति अतः रूपत्रयं जायते रूपत्रयं जायन्ते इति न उच्यते रूपत्रयं जायते तीन रूप होते हैं त्रिसंख्यां दृष्ट्वा जायन्ते इति न वक्तव्यं रूपत्रयं जायते रूपद्वयं भवति द्वयम् इति एकवचनं
पूर्वभावोऽप्यत्र पक्षे वक्तव्य प्रकर्षयोगात् प्राक् स्त्रीत्वस्य विवक्षितत्वाद् वा सिद्धम्। प्रकर्षयोगात् प्राक् स्त्रीत्वस्य अविवक्षितत्वाद् वा सिद्धम्। स्त्रीत्वम् अत्र अविवक्षितमस्ति, तर्हि पूर्वभावोऽप्यत्र पक्षे वक्तव्य। आन्मयता तो यहाँ 3 रूप बना। रूपत्रयम् इति वदामि अहम्। श्रेयसी दीर्घस्य ह्रस्वस्य पूर्णभावस्य। विदुषीतरा विदुषीतरा विद्वत्तरा। विदुषीतरा इत्यर्थे विद्वत्तरा इति शब्दोऽपि भवति। आन्मयता समानाधिकरण जातीय समानाधिकरण उत्तर पदे समानाधिकरणे उत्तर पदे जातीय च प्रत्यय परता महता आकारादेशो भवति। महादेव महाब्राह्मण महाबाहु महाबल। उनकी जो श्रेयसी शब्द बनाया इसीलिए तरफ प्रत्यय करेंगे तो 2 प्रत्यय अतिशय हो जाएंगे। तरफ और एक ही पुत्र श्रेयसी तरफ। श्रेयसी शब्दः पृथक् अस्ति न। श्रेयसी इयमपि श्रेयसी इयमपि श्रेयसी। इयम् अनयोरति अतिशयेन श्रेयसी इति श्रेयसीतरः। तं पूर्वं तु श्रेयसी इति प्रशस्याः सन्ति इमाः। प्रशस्यासु इयम् अतिशयेन प्रशस्या इति श्रेयसी तमा अथवा तरा। दो इमौ इमे प्रशस्ये, ये 2 ब्राह्मणी प्रशस्य हैं। इयम् अनयो अतिशयेन श्रेयस प्रशस्या इति श्रेयसी तरा। नहीं श्रेयसी इति वक्तव्यम्। इयम् अनयोर अतिशयेन प्रशस्या इति श्रेयसी। पुनः काचित् श्रेयसी अस्ति अपरापि श्रेयसी अस्ति, पुनः तयोः एका श्रेयसी अधिका अस्ति इति श्रेयसी तरा। एका विदुषी अस्ति सर्वे विदुष्यः। द्वौ विदुष्यौ द्वे विदुष्यौ द्वे इति वक्तव्यम्। द्वे विदुष्यौ इयम् अनयो अतिशयेन विदुषी इति विदुषीतरा। इयमपि विदुषी अस्ति इयमपि विदुषी इयमपि विदुषी। तत्र विदुषीतरा इति वक्तव्यम्। विदुषीतरा। आन्मयता समाने महादेव महाब्राह्मण महाबाहु महाबल महाजातीय समानाधिकरण जातीय रीति किम महता पुत्रो महत् पुत्र लक्षणोक्तत्वादेवत्र न भविष्यति इति चेत् कथयन्ति। अत्र लक्षण प्रतिपदोक्त परिभाषा आगमिष्यति। यस्तने मया उद्धृता आसीत्। लक्षणोक्तत्वादेवत्र न भविष्यति, प्रतिपदोक्तं नास्ति। तत्र सन महत् परमोत् मोत्कृष्टा पूज्यमाने इति सूत्रेण यत्र समासो भवति तत्र एतत् सूत्रं कार्यं करिष्यति। द्वितीय अध्याये प्रथमे पादे सन महत् परमोत् मोत्कृष्टा इति सूत्रेण यत्र कार्यं भवति तत्र एतत् कार्यं करिष्यति। तर्हि लक्षणोक्तत्वादेवत्र न भविष्यति। एतत् तु सामान्यलक्षणेन अत्र महता पुत्रो महत् पुत्रः षष्ठी समासः क्रियते। तर्हि सन महत् इति सूत्रेण समासो यत्र भवति तदैवान् महता इति प्रतिपदोक्त समासः एव ग्रहीष्यते, न तु लक्षणोक्तः। बहुव्रीह्योऽपि न स्यात्। पुनस्तु यदि एवं विचार्येत्, एवं विचारः क्रियते चेत् बहुव्रीह्योऽपि न भवितुमर्हति, तदपि लक्षणोक्तमेव भवति। अतः सा परिभाषा अत्र न आनेया। यदि सा आनीयते तदा इष्टमपि बाधितं भवति। इष्टप्रयोगः अपि तत्र बाध्यते। यथा महाबाहु महान् बाहुर अस्ति अस्य इति बहुव्रीहि क्रियते, तदा
महत् शब्द से आकारादेशो जाता महाबाहु तदर्थम समानाधिकरण ग्रहणं वक्तव्यम् तदर्थम समानाधिकरण ग्रहणं वक्तव्यम् समानाधिकरणे आत्वं भवति न तु लक्षण प्रतिबोधक परिभाषया कार्यं चालनीयम् समानाधिकरण ग्रहणं कर्तव्यम् अमहान् महान् संपन्नो महद्भूतश्चन्द्रमा इत्यत्र गौणत्वात् महदर्थस्य न भवति आत्वम् गौणत्वात् महदर्थस्य आत्वं न भवति गौण मुख्य और मुख्य कार्य संप्रत्यय अमहान् महान् संपन्नो महद्भूतश्चन्द्रमा इति उच्यते न तत्र किमर्थं न भवति अत्र आत्वं महद्भूतश्चन्द्रमा महदर्थः गौणो जाता अत्र इति कृत्वा गौण मुख्य मुख्य कार्य संप्रत्यय गौण कथम अस्ति महदर्थः अत्र च्यन्त स्थले अमहान् इति प्रकृति अस्ति महान् इति विकृतिरस्ति गौण कथमस्ति इति चेत् च्यन्त स्थले प्रकृति च्यन्ते प्रकृतौ वर्तमानात् विकृत्यर्थात् च्वी भवति विकृतिवाचकात् च्वी भवति परं प्रकृतौ वर्तमानात् भवति तर्हि महदर्थ यथा शुक्ल शुक्ल संपद्यते शुक्ल शब्दो अशुक्ले वर्तमान सन् प्रत्ययम् उत्पादयति तर्हि अत्रापि महदर्थः अमहति वर्तमान सन् च्वी प्रत्ययमानयति तो अमहान् महान् संपन्न च्वी प्रत्ययो अस्ति न तर्हि अत्र अमहति महान् शब्दो वर्तते अमहान् यः कश्चित् शब्दः स्वमर्थं न ब्रूयात् अपितु अपरस्मिन् अर्थे आरोप्येत तदा तस्य अप्रधानता भवति मुख्यार्थो न भवति गौणार्थता जायते अमहान् प्रकृति महान् विकृति विकृति इति परिवर्तित रूपं परिणमित रूपम् अमहान् इति अस्ति तस्य पूर्वं यत् पूर्वं रूपम् अस्ति तत् प्रकृति रूपम् उत्तरं रूपं विकृति रूपम् यथा शुक्ल शुक्ल संपद्यते शुक्लः प्रकृति तत्र एवम् उच्यते विकृतिस्तु किंचित् अवर रूप किंचित् गुणस्य अवरत्वं जायते तदा विकृति स्यात् यदा प्रकृतिरस्ति एवम् उच्यते एका प्रकृतिर्भवति अपरा विकृतिर्भवति अपरा संस्कृतिर्भवति संस्कृति तु गुणानाम् उत्कर्षो जायते विकृत्यां तु अपकर्षो भवति प्रकृति तु तथैव तिष्ठति एवं व्याख्यान्ति जनाः उपदेशे यदा व्याख्यानं कुर्वन्ति तदा एवं व्याख्यान्ति परमत्र तु व्याकरणे एवं न विचार्यते यत् प्रकृति अवरा भवति नहीं प्रकृति महती भवति विकृतिश्च तद् अवरा जायते संस्कृति उपरि गच्छति एवम् अत्र नावलोक्यते यहाँ विकृति और संस्कृति एक ही हैं यहाँ पर विकृति और संस्कृति एक ही विकृति तद्भवति यत् भूतेति कृता प्रत्ययो भवन क्रियाया कर्त्री अमहति उत्पन्न च्यन्ते प्रकृति कर्त्री भवति विकृति वा कर्त्री भवति एवं कश्चित् विचारयति च्यन्त स्थले प्रकृति कर्त्री भवति विकृति वा कर्त्री भवति प्रकृति कर्त्री भवति यथा पटी भवन्ति तन्तवा अपटो अपटः तन्तवा पटः संपद्यते अपटः तन्तवा पटः संपद्यन्ते अपटः अपटः पटो भवति अपटः पटः संपद्यते तर्हि पटी भवन्ति तन्तवा भवन्ति इति बहुवचनम् आगतम् तत्र तु
विकृतिवाचक तो एकवचनान्त एव अस्ति, परं प्रकृतिवाचक बहुवचनान्त अस्ति। अपट शब्देन तन्तवा गृह्यन्ते, अपट शब्देन तन्तवा गृह्यन्ते। संघी भवन्ति ब्राह्मण, असंघ संघ संपद्यते, असंघा इति ब्राह्मणा बहुवचनान्ता सन्ति, तस्य तेषां संघः संपद्यते इति संघी भवन्ति ब्राह्मणा एवम् उच्यते। महत् शब्दो और भूत शब्दस्य एकस्मिन् अर्थे चन्द्रमसि वर्तते, समानाधिकरणात् आत्मं प्राप्नोति। महत् भूतश्चन्द्रमा, महत् शब्दोऽपि भूत शब्दश्च एकस्मिन् अर्थे चन्द्रमसि वर्तते। अभूतद्भावे चिर्विधीयते, अभूतद्भावः क्या है? कारणस्य विकारात्मना भूतस्य विकारात्मना भावात्। अभूतद्भावः कोऽस्ति? कारणस्य विकारात्मना भूतस्य, कारण जो विकारात्मना विकार स्वरूपेण यह अभूत अस्ति कारणं, कारणस्य विकारात्मना अभूतस्य, विकार के रूप में अपरिणत जो कारण, विकार रूपेण अभूतस्य अपरिणतस्य कारणस्य तदात्मना भाव, विकारात्मना भाव, विकार रूपेण भाव, तत्र प्रकृति कर्त्री न विकृति। तथा च संघी भवन्ति ब्राह्मणा, पटी भवन्ति तन्तवा, अत्वं त्वं संपद्यते त्वद्भवति इति। यथा अत्वं त्वं संपद्यते त्वद्भवति भवति त्वद्भवसि भवति, तत्र एवं प्रश्नः क्रियते, अत्वं त्वं संपद्यते त्वद्भवति इति भवति अथवा त्वद्भवसि इति भवति। त्वद्भवति इति भवति, त्वद्भवसि इति भवति, भवसि भवति इति भवति। यतोहि च्यन्त स्थले प्रकृति कर्त्री भवति, न विकृति। प्रकृति आश्रयेण बहुवचनं वा प्रथम पुरुष इत्यादिकं वा भवति। बहुवचन प्रथम पुरुषौ दृश्यते, प्रकृति आश्रयेण बहुवचन प्रथम पुरुषौ दृश्यते, न विकृति आश्रयेण एकवचन मध्यम पुरुष। ततश्च भूत इति कृता प्रत्ययो भवन क्रियाया कर्त्री अमहति उत्पन्न, न तो विकारे महति। ततः किम अमहतो भूतेन समानाधिकरणं न तो महता। यत् भूत शब्देन सह भवत् शब्द समानाधिकरणं नास्ति, महत् शब्द समानाधिकरणं नास्ति, भूत शब्देन सह अमहत् शब्देन सह समानाधिकरणम् अस्ति। अमहान महान संपन्ना महत् भूता इत्यत्र भूत शब्दस्य महत् शब्देन सह समानाधिकरणं नास्ति। केन सह अस्ति? अमहत् शब्देन सह समानाधिकरणम् अस्ति इति कृत्वा अत्र आत्मं न भवति। तथा प्रत्ययो भवन क्रियाया कर्त्री, भवन क्रियायाः कर्ता को अस्ति? भू धातु क्ता प्रत्यय अकर्मकत्वात् क्ता प्रत्यय कर्तृकारके उत्पन्न, परं कर्तात्र को अस्ति? भवन क्रियाया कर्ता महान नास्ति, अमहान अस्ति। भवन क्रियायाः यः कर्ता अस्ति तस्मिन् क्ता प्रत्यय आगता, कर्तृकारके गत्यर्था कर्मश्ली सिंह स्थास वजन रुचिर्तिभ्यश्च अकर्मक धातुभ्यः कर्तृकता भवति। तर्हि कर्तृकता भवति चेत् कर्तृसाधने भवति। क्रियाया साधनम् अत्र प्रकृतिवाचको अस्ति, विकृतिवाचको वा? विकृतिवाचको वा प्रकृतिवाचको वा? क्रियाया कर्ता को अस्ति इति जिज्ञासायां प्रकृतिरेव कर्तृरूपेण च्यन्त स्थले अविधीयते, प्रकृतिरेव विधीयते। भवन्तः यदा संस्कृतेन भाषन्ते तदा वो किं भवति? यथा अहम् आङ्ग्लभाषां वदामि तदा तत्र बैरियर् आगच्छति, तत्र मार्गः मार्गं नान्वेषयितुं शक्नोमि।
आगे क्या बोले, खड़े हो जाते, जाम हो जाता है ट्रैफिक है। तथैव भवति परम एतत्तु वदनेन अवसरिष्यति। यदि कश्चित् एवं विचारयिष्यति, अहं तु यदा तदैव वक्ष्यामि, यदा यदा फ्लो निरन्तरं, प्रवाह निरन्तरं भवेत्, तदा प्रवाहस्तु एवं न भविष्यति। संस्कृतं पठितवन्तोऽपि न भाषितुमर्हन्ति, व्याकरणम् अपठितारापि संस्कृतेन भाषन्ते। व्याकरणं ये न जानन्ति तेऽपि संस्कृतेन भाषितुमर्हन्ति। येषाम् अभ्यासः अस्ति। हम्म? अधिकं मौनं मितभाषिणः सन्ति, ते भाषणपटवः न भवितुमर्हन्ति हैं। यदा काशीराम महोदय अस्ति, शान्ति भूय तिष्ठति, तदा अस्य पृथक् लाभः अस्ति। अयं मितभाषी अस्ति, तस्य लाभः पृथक् अस्ति, परम् अयं लाभः न प्राप्तुं शक्यते। हैं? वाक् चपला भवन्ति न, ते शीघ्रं भाषणे पटवः जायन्ते न। हैं? तर्हि अत्र गुणत्वात् महदर्थस्य न भवति अर्थम्। गुण महदर्थो गुणः कथमस्ति इति प्रश्ने किम् उत्तरिष्यते? हम्म? प्रकृति प्रधान होता हम्म। परम क्वचित् न विकृते कर्तृत्वमासीत् समानाधिकरणाश्रय पुंस्भावो विधीयते, एतदपि अस्ति। द्विविधः प्रयोगः प्राप्यते। समानाधिकरणाश्रय पुंस्भावस्तु भवति, परम एतदात्वादिगं न भवति। क्रियापदमपि तथा न भवति। पुरुषवचन इत्यादिकं प्रकृति अनुसारम् एव भवति, परं पुंस्भावः भवति। किं कुर्मः? तद् एवमेव अस्ति। शब्दानां प्रयोगः एवमेव श्रूयते। अतः श्रीविषये द्वयोरपि प्रकृति विकृत्यो कर्तृत्वं विवक्ष्यते कदाचित्। यदि विकृते कर्तृत्वम् आसीत् प्रत्यय, यदा च एको अर्थो प्रकृति विकारात्मकः आश्रियते तदा परिणाम व्यवहारः। जहद धर्मांतरम पूर्वम उपादत्ते, यदा परम धर्मांतरम पूर्वम धर्मांतरम जहत, यदा परम उपादत्ते तत्वाद प्रच्युतो धर्मी परिणाम स उच्यते। परिणाम किं भवति? सोना सोने रूप को ना छोड़े, तत्वाद अप्रच्युतो धर्मी, स्वर्ण स्वर्णत्वम अपरित्यज्य पुनः धर्मांतरम यदि उपादत्ते, पूर्व धर्मम जहाति उत्तरम धर्मम स्वीकरोति, तदा स परिणाम व्यवहारम लभते। जहद धर्मांतरम पूर्वम उपादत्ते यदा परम तत्वाद प्रच्युतो धर्मी परिणाम स उच्यते। हम्म।
महदात्वे घास कर विशिष्टेषु संज्ञानम कुमुद्वचनम च असमान घास कर विशिष्टेषु संख्यानम महदात्वे कुमुद्वचनम च असमानाधिकरणार्थम कुमुद्वचनमपि उक्तं वक्तव्यं महत्याघास महाघास कुमुद्वचनं कृतम् आत्ममपि कृतम् महत्याकर महाकर महत्या विशिष्ट महाविशिष्ट अष्टाकपाले हविषीप संख्यानम अष्टाकपालं पुरोडासं निर्वपेत कपाले अष्टन शब्द से आकारादेशो वक्तव्य हविषी हविषी दिगम अष्टकपालं ब्राह्मणस्य ब्राह्मण के 8 कपाल होते हैं एकादश कपालं राजन्यस्य द्वादश कपालं वैश्यस्य एवं किमपि उच्यते अष्टाकपाले हविषीप संज्ञा अष्टकपालं ब्राह्मणस्य अत्र आकारादेशो न जाता अष्टकपालम एकादश कपालम द्वादश कपालम एवं कपालम तत्र पुरोडास निर्मीयते अष्टकपाले अष्टसु कपालेषु अथ एकादशसु कपालेषु अथ द्वादशसु कपालेषु कपाला भवन्ति ठिक्री भवन्ति गोलाकारं तत्र अग्नौ स्थाप्य एक द्वे त्रीणि चत्वारि तत्र कपालानि भवन्ति अथवा एकः द्वौ त्रयः चत्वारः कपाला भवन्ति तेषु उपरि पुरोडासा निर्मीय सर्वमपि स्थाप्यते अष्टसु कपालेषु यदा परिपक्वं भवति अष्टकपालं पुरोडासं निर्वपेत् पुनः एकादशसु कपालेषु स्थापयित्वा पुरोडासः निर्मीयते तन्निर्मितः पुरोडासः पुनः हवि रूपेण अग्नौ प्रदीयते एकादश कपालं निर्वपेत् द्वादश कपालं निर्वपेत् 8 कपाल ब्राह्मण के 8 कपाल जो 8 कपालों का समूह और 11 कपाल क्षत्रिय के 12 कपाल वैश्य के अष्टाकपाले अभिषिप्त संख्या अष्टाकपालं पुरोडासं निर्वपेत् गवि से युक्ते अष्टना उपसंख्यान करते हैं गवि से युक्ते अष्टना उपसंख्यान करते हैं अष्टागवेन शकटेन युक्ते दिगिम अष्टगवम ब्राह्मणस्य तपरकरणम स्पष्ट युक्ते दिगिम अष्टगवम ब्राह्मणस्य तो यहाँ नहीं होगा गोरत दिल की तस् प्रत्यय हो जाता है अष्टगवम इत्यत्र गवि से युक्ते अष्टनव संज्ञा अष्टागवेन शक्तेन युक्तेतिम अष्टगवम अष्टागवेन शक्तेन अत्र गवि से युक्ते अष्टना संख्यानं करणं स्पष्ट एकदा हम आगच्छामि एकदा गच्छामि गवि युक्ते गवि शब्द उत्तर पदे युक्तार्थे गम्यमाने अष्टौ गावः बैल युक्त हैं जिस गाड़ी में
अष्टागवेन शक्तेन। एवं विभूति में अष्टकपालम अष्टानां कपालानां समाहार इति अष्टकपालम समाहार द्वंद्व समासो अस्ति। अष्टकपाली इति भवति स्म, परं पात्रादिभ्यः प्रतिषेधाय वार्तिकेन तत्र नपुंसकत्वं जातं, स्त्रीत्वं प्रतिषिद्धम्। द्यष्टना संख्यायाम अबव्रियसित्यो। द्व्यष्टनित्यतयोर आकारादेश भवति संख्यायाम उत्तरपदे अबव्रियसित्यो। द्वादश द्वाविंशति द्वात्रिंशत् अष्टादश अष्टाविंशति अष्टात्रिंशत् द्वादश द्वाविंशति द्वात्रिंशत् अष्टादश अष्टाविंशति अष्टात्रिंशत्। द्वाविंशति द्वात्रिंशत् आकारादेश जाता। ज्येष्ठना इति किं पंचदश, संख्यामिति किं द्वैमातुरा अष्टमातुर, संख्यामिति किं द्वैमातुर। द्विअष्टना इति किं पंचदश, द्विशब्द अष्टन शब्दश्च अत्र नास्ति। संख्यामिति किं द्वैमातुरा मातृशब्दो अस्ति, संख्यावाची शब्द परे नास्ति। अबहुव्रीयसित्यो इति किं द्वित्रा द्विदश, अत्र बहुव्रीहि समासो अस्ति, द्वौ वा त्रयो वा। द्विर्दश इति द्विदशः दो बार 10। द्व्यशीति, अत्र अशीति शब्दः परे अस्ति इति कृत्वा आकारादेशो नास्ति। अशीति बहुव्रीहि समासेपि न भवति, अशीति परेपि न भवति आकारादेश। प्राक् शतादिति वक्तव्यं माभूत् द्विशतम द्विसहस्त्रम। द्विशतम का क्या अर्थ होगा? 102। प्राक् शतादिति वक्तव्यम इमाभूत् द्विशतम 102, द्विसहस्त्रम 100 1002, अष्टशतम 108, अष्टसहस्त्रम 1008। त्रय त्रितितस्त्रयसित्येम आदेशो भवति। संख्यायाम अबहुव्रीयसित्यो त्रयोदश त्रयोविंशति त्रयस्त्रिंशत् त्रयोदश त्रयोविंशति त्रयस्त्रिंशत्। संख्यामित्ते द्वैमातुर त्रैमातुर, अत्र संख्यावाची परे नास्ति। अबहुव्रीयसित्यो बहुव्रीहि समासे त्रिदशः त्रिअशीति, अशीति परे अस्ति। अत्र प्राक् शतादित्ये त्रिशतं त्रिसहस्त्रम् अत्र न भवति। शतात् पूर्वं पूर्वम् एव भवति आकार त्रयादेश। विभाषा 44 प्रभृतौ सर्वेषां 44 प्रभृतौ संख्यायाम् उत्तरपदे बहुव्रीहि अशीत्यो सर्वेषां द्व्यष्टन्त्रितेषां यदुक्तं तद्विभाषा भवति। सर्वेषां द्व्यष्टन्त्रितेषां यदुक्तं तद्विभाषा भवति। द्विचत्वारिंशत् द्वाचत्वारिंशत् त्रिचत्वारिंशत् त्रयः पञ्चाशत् द्विचत्वारिंशत् द्वाचत्वारिंशत् त्रिपञ्चाशत् त्रयः पञ्चाशत् अष्टपञ्चाशत् अष्टापञ्चाशत् विकल्पेन अस्ति आकारादेश। सर्वेषां ग्रहणं त्रयाणामपि तथा स्यात्। सर्वेषां ग्रहणम् एतदर्थमस्ति यत् त्रयस्त्रय इति विषयेपि भवति। द्व्यष्टन संख्या बहुव्रीयसित्यो उपरिष्टादि यत् सूत्रद्वयमस्ति द्वयोरपि विषये, सूत्रद्वयोरपि विषये
एतद् भवति। प्राक् शतादिते द्विशतम् अष्टशतम् त्रिशतम्। द्विशतम 102 200 को कितने से द्वे शते अलग अलग एक साथ द्वे शते शतद्वयम् शतद्वयम् इति वक्तव्यम्। समास का कोई कारण नहीं द्वि अधिकं शतं द्विशतमेव भवति। अष्टशतं त्रिशतं हृदयस्य लेखितलासेषु हृदयस्य हृत् इत्ययम् आदेशो भवति। लेख यत् अण् लास् इत्येतेषु परतः हृदय शब्दस्य हृत् आदेशो भवति। लेख पर शब्दे परतः यत् शब्दे परतः अण् शब्दे परतः लास् इत्येतेषु परतः हृदयं लिखति इति हृल्लेख हृदयं लिखति इति हृल्लेख। अत्र अण् प्रत्यय जाता है कर्मण्यण्। पुनः हृदयस्य प्रियं हृद्यम् अत्र प्राग्हिताद् यत् जाता है। हार्दं हृदयसिदम् अत्र तस्येदम् इत्यर्थे प्राग्दिवितो अण् जाता है। प्राग्हिताद् यत् प्रत्ययो भवति हृदयस्य प्रियम्। हृदयस्य प्रियम् इत्यर्थे हृद्यम्। लास हृदयस्य लास उल्लास हृल्लास। अत्र लस् धातो घै प्रत्यय अस्ति हृल्लास भावे घै लसनम लाश। लेख इति अनन्तस्य ग्रहणम् इष्यते। लेख इति अनन्तस्य ग्रहणम् इष्यते। गई तो हृदयस्य लेखो हृदय लेखा। लस श्लेषण क्रीडनयो अनन्तस्य लेखा भवति। घै प्रत्यय भी लेखा भवति परमत्र इष्टि अस्ति अनन्तस्य ग्रहणम् इष्यते। घै तु हृदयस्य लेखो हृदय लेखा भवति न तु हृल्लेखा। एतदेव लेख ग्रहणं ज्ञापकम् उत्तरपदाधिकारे प्रत्यग्रहणे तदन्त अग्रहणस्य। उत्तरपदाधिकारे प्रत्यग्रहणे तदन्त ग्रहणं न भवति। यदि तदन्त ग्रहणं भवेत् तदा लेख ग्रहणं न कुर्यात्। अण् ग्रहणेनैव अनन्तस्य ग्रहणं भविष्यति। अण् ग्रहणेनैव अनन्तस्यापि ग्रहणं भविष्यति। वा शोक्षे रोगेषु शोक्षे रोग इत्येतेषु परतः हृदयस्य वा हृत् इत्ययम् आदेशो भवति। शोक शब्दे शे शब्दे रोग शब्दे च परतः हृदयस्य वा हृत् इत्ययम् आदेशो भवति। हृत् शोक हृदय शोक से प्रत्यय सौहार्द्यम सौहृदयम् सौहार्द्यम सौहृदयम्। अत्र हृत् शोक हृत् आदेश हो जाता स्तोस्तु नश्चु सछोटी हृत् शोक हृदय शोक से प्रत्यय सौहार्द्यम सौहृदयम् सौहार्द्यम भवति उभयपद वृद्धि। हृदभग सिन्धन्ते पूर्वपदस्य च उभयपद वृद्धि और सौहृदयम् ब्राह्मणादित्वात् से अस्ति। हृदयादेश पक्षे हृदभग सिन्धन्ते पूर्वपदस्य रोगे हृदरोग हृदय रोग हृदय शब्देन समानार्थो हृत् शब्द प्रकृत्यंतरम अस्ति। हृदय शब्द के समान अर्थ वाला हृत् शब्दों भी अस्ति। तेनेव सिद्धे विकल्प विधानम प्रपंचार्थम तेनेव रूपम रूपद्वयं सेत्स्यति। पुनः किमर्थम अत्र हृदयस्य हृत् विधानम क्रियते प्रपंचात्। पादस्य पदाज्यातिगो पदेषु पादस्य पद इत्ययम् आदेशो भवति। आजि आति ग उपहत इत्येतेषु उत्तरपदेषु पादस्य पद इत्ययम् आदेशो भवति। आजि परता आति परता ग उपहत इत्येतेषु पर उत्तरपदेषु
पादाभ्याम अजति इति पदाजी। पादाभ्याम अजति, पादाभ्याम अतति इति पदाति। अजि अतिभ्याम पादिचोणादि का इण प्रत्यय तत्र अजेर विभावो न भवति, अतएव निपातनात्। अजेर विभावो न भवति। पादाभ्याम गच्छति इति पदगः, पादेन उपहत पदोपहत। पादाभ्याम अजति इति पदाजी, पादाभ्याम अतति इति पदाति। पादाभ्याम अजति इति पदाजी, पादाभ्याम अतति इति पदाति। क्या अर्थ है? पैरों से जो जाने वाला, पदाजी पदाति दोनों का एक अर्थ है। पदार्थी का इसको दे रखा है पैदल से ना। पादाभ्याम अतति पदाजी अपि वैस्थे भवति। पादस्य पद आदेशो भवति। लुप्त प्रथमान्त अस्ति पद। आजी आति गो ग उपहतेषु परतः। अजेर विभावो न भवति, अतएव निपातनात्। पादाभ्याम गच्छति इति पदग, पाद शब्द से पदादेश, गच्छति इति ड प्रत्यय जाता ग। पादेन उपहत पदोपहत। पाद शब्दो वृषादित्वात् आद्युदत्त। पाद शब्दो वृषादित्वात् आद्युदत्त। तस्य स्थाने पदादेश उपदेशे वन्तो धातु निपात्यते। तस्य स्थाने पदादेश, पाद शब्दो वृषादित्वात् आद्युदत्त, तस्य स्थाने पदादेश उपदेशे वन्तो धातु निपात्यते। तेन पदोपहत इति तृतीया कर्मणि इति पूर्वपद प्रकृति स्वरत्वेन अन्तो धातत्वं भवति। पदार्थी में आकार कहाँ से आता है? पदार्थी शब्द में आकार कहाँ से आता अत धातुरस्ति न, तर्हि अत धातो प्रत्यय अस्ति, आति जाता, इण प्रत्यय अस्ति, अतो बधाया वृद्धि जाता। तर्हि पाद शब्दो वृषादित्वात् आद्युदात्त, तस्य स्थाने पदादेशोऽपि उपदेशेवन्तो धातु निपात्यते। पाद शब्द आद्युदात्त आसीत्, पदादेशस्तु अन्तोदात्त निपात्यते। पदोपहत इति तृतीया कर्मणि पूर्वपद प्रकृति स्वरत्वेन अन्तोदात्तत्वं भवति। पदाजी पदाति पदग इत्येतेषु कृत् स्वरेण समासस्य अन्तोदात्तत्वम्। पदोपहत इत्यत्र तु द इति तृतीया कर्मणि पूर्वपद प्रकृति स्वरत्वेन अन्तोदात्तं, द इति उदात्त जाता। पदोपहत पादेन उपहत पदोपहत द इति। पदाजी पदाति पदग इत्येतेषु कृत् स्वरेण समासस्य अन्तोदात्तं भवति। जी इति अन्तोदात्त, ति इति अन्तोदात्त, पदग इति ग अन्तोदात्त। यतोहि किम् अभूत्? पदाजी पदाति पदग इत्येतेषु कृत् स्वरेण समासस्य अन्तोदात्तत्वम्। पदोपहत इति तृतीया कर्मणि इति पूर्वपद प्रकृति स्वरत्वेन अन्तोदात्तत्वं भवति। पदाजी पदाति पदग
गति कारको पदात् कृत इति कृत स्वरेण अन्तोदात्तत्वम् मतलब प्रकृति स्वरो भवति प्रकृति स्वर किम् अस्ति अत्र तर्हि प्रत्यय स्वरेण अन्तोदात्त एव भविष्यति प्रकृति स्वर किम् अस्ति कृत स्वरेण समासस्य अन्तोदात्त एव भविष्यति गति कारको पदात् प्रकृति स्वरे कृते पद शब्द अन्तोदात्तत्वं निपात्यते तदा तत्सति शिष्टत्वं स्यात् ततश्च पदादि पदादि सति शिष्ट सरस बलिस्ता उपदेश अवस्थायां तो अन्तोदात्त निपातने कृत स्वर एव सति शिष्टो भवति कृत स्वर एव सृष्टति अतस्तेन समासस्य अन्तोदात्तत्वं भवति न पद शब्दस्य पदादि पदादि पदगा इत्यत्र पद शब्दस्य अन्तोदात्तत्वं न भवति समासस्य अन्तोदात्तत्वं भवति यतो हि पूर्ववचन उपदेश अवस्थायामेव पद शब्द अन्तोदात्तत्वं निपात्यते पुनः पादाभ्याम अजति यतति पादाभ्याम गच्छति इत्यत्र सतिशिष्टः कृत्स्वराय सतिशिष्टो भवति पद्यत्य अतदर्थे यत् प्रत्यय परतः पाद शब्द पद इत्यम आदेशो भवति अतदर्थे पादो विद्यन्ति पद्यः शर्करा पद्यः कंटकः पादो विद्यन्ति पद्यः शर्करा पद्यः कंटकः अत्र यत् प्रत्ययो जाता चरति अर्थे किमस्ति विद्यन्ति विद्यत्य धनुषा इति यत् प्रत्ययो जाता तर्हि पद इत्येम आदेशो भवति दकारान्तः अतदर्थे पादो विद्यन्ति अतदर्थे इति किं पादार्थम् उद्गम पाद्यम् अत्र पदादेशो नास्ति अत्र तु तदर्थं पादा तस्मै इदं पादार्थम् उद्गम पाद्यम् इति भवति तादर्थे यत् पदभावे इके चर्तोपसंख्यानं पदभावे इके परता चर्तोपसंख्यानं पादाभ्यां चरति पदिकः परपादिभ्यः ठन् पाद शब्दात् ठन् प्रत्यय शरीरावयववचनस्य पाद शब्दस्य ग्रहणम् इष्यते शरीरावयववाचिनः पाद शब्दस्य ग्रहणम् इष्यते तेन पर्णपाद्मा शताद्यत् इति पदादेशो न भवति द्विपाद्यं त्रिपाद्यं पर्णपाद्मा शताद्यत् इत्यत्र पदादेशो न भवति शरीरावयववचनस्य पाद शब्दस्य ग्रहणम् इष्यते तेन पर्णपाद्मा शताद्यत् पदादेशो न भवति द्विपाद्यं त्रिपाद्यं हिम काशी हतिषु च इष्यते इष्टि भवति न शरीरावयववचनस्य पाद शब्दस्य ग्रहणम् इष्यते यथा इष्टयापि अत्र संगृहीता सन्ति वार्तिक मध्ये एतदपि स्यात् शरीरावयववचनस्य शरीरावयववचनस्य पाद शब्दस्य ग्रहणम् इष्यते अस्ति शरीरावयववचनस्य पाद शब्दस्य ग्रहणम् इष्यते तेन पर्णपाद्मा शताद्यत् इत्यत्र पदादेशो न भवति द्विपाद्यं त्रिपाद्यं पर्णपाद्मा शताद्यत् इत्यत्र पदादेशो न भवति शरीरावयवाची लिया है तो दो पाद संबंधी तीन पाद पाद शब्द शरीर अवयवाची नास्ति तेन कृतम् इत्यर्थे यत् प्रत्ययो अस्ति अत्र हिम काशी हतिषु च हिम काशी हति इत्येतेषु पाद शब्दस्य पद इत्येम आदेशो भवति हिम पद हिमं काशिन अथ पद काशिनो यान्ति हति पद्धति है काशिन इति अथ पद काशिनो यान्ति
हति पद्धति। पद्धति का क्या अर्थ हुआ इसमें? पादाभ्याम हन्यते इति पद्धति। पैरों से चलते हैं जिस पर पादाभ्याम हन्यते गम्यते। हन धातु अन्य हन हिंसा गत्यो पादाभ्याम हन्यते गम्यते पद्धति। हिम कासिन हति इत्येतेषु पाद शब्दस्य पद इत्ययम् आदेशो भवति। हिम पद हिमम, कासिन पद काशिनो यान्ति, हति पद्धति। ऋचा से ऋक् संबंधिन पाद शब्द शे परता पद इत्ययम् आदेशो भवति। पच्छो गायत्रीं संसति। शे परता पद आदेश। ऋक् संबंधिन पाद शब्द से पद इत्ययम् आदेशो भवति। पादम पादम संसति पच्छो गायत्रीं संसति। संख्यैक वचनाचे विषयमिति शस् प्रत्ययः। ऋचा इति किं? पादशः कार्षापणं ददाति। ऋचा इति किं? पादशः कार्षापणं ददाति। पादशः कार्षापणं ददाति। ऋक् संबंधी पाद शब्दो नास्ति, पद आदेशो नास्ति अत्र। ये जो है ना, शस् प्रत्यय से एक देशम अनुक्रियते, एक देशानुकरणम अस्ति। शस् शब्दस्य शे इति निर्दिष्टम, एक देश। शस् का शय ले लिया। वा घोष मिश्र शब्देषु, घोष मिश्र शब्दितेषु उत्तर प्रदेशु पाद शब्दस्य पद इत्ययम् आदेशो भवति। पद घोष, पाद घोष, पन मिश्र, पाद मिश्र, पद शब्दः, पाद शब्दः। निष्के चेति विग्रहम्, पन निष्क, पाद निष्क। उदकस्य उदः संज्ञायाम्, उदक शब्दस्य संज्ञायां विषये उद इत्ययम् आदेशो भवति। उत्तर पदे वर्त परता। उद्मेघो नाम यस्य उद्मेघी पुत्र, उदकस्य उद इति आदेशो भवति। औदमेघी पुत्र, उदवाहो नाम यस्य उदवाही पुत्र। उदक को उद होता है और कब उत्तर पद के पर रहते, उदवाहो। संज्ञा किम? उदकगिरी, यहाँ नहीं होगा। संज्ञा उत्तर पदस्य उदक शब्दस्य उदादेशो भवति इति वक्तव्यम्। संज्ञायाम् उत्तर पदस्य उदक शब्दस्य, जैसे लोहितोद, शील नीलोद, क्षीरोद संज्ञा सन्ति इमा। क्षीरमुदकं यत्र तथा लोहितोद, लोहितमुदकं यत्र, नीलमुदकं यत्र, क्षीरमुदकं यत्र। पेशं वास वाहन्तीषु च। पेशम वास वाहन और धीते तेषु उत्तर प्रदेशु उदक शब्द से उदित्यम आदेश भवति। उदपेशम पिनष्टि, उदकेन पिनष्टि, स्नेहन पिशयति नमूल। उदकस्य वास उद्वास, उदकस्य वाहन उद्वाहन, उदकम धीयते अस्मिन् इति उदधी। एकलादौ पूरयितव्यन्यतरस्याम्, उदकस्य उद इति वर्तते। एकः असहाय तुल्य जातीयेन अनंतरेण हलादिना, हल हलाविना
हलाविना हल आदिर्यस्य उत्तरपदस्य तदेकलादि तस्मिन् एकलादौ पूरयितव्यवाचिनी अन्यतरस्याम् उदकस्य उदादेशो भवति। अभी साइड से साइलेंट। हाँ, एक अलादि का अर्थ है एक असहाय तुल्य जातीन अनंतरेण हला विना हल आदिर यस्य उत्तर पदस्तदेक अलादि तस्मिन् एक अलादौ पूरितव्य वाचिनी अन्यतरस्याम् उदकस्य उदित्यम् आदेशो भवति। उदकुंभ उदकुंभ उदपात्रम उदकपात्रम यदा एक अलादौ इति किम् उदक स्थालम एक अलादि नास्ति हल आदि विद्यते परम एक असाय हल आदौ नास्ति ससाय हल वर्तते। स्थालम इति सकार थकार हलद्वयम् अस्ति। पूरयितव्य इति किम् उदक पर्वत पूरयितव्यवाची तु जलादिकं भवति तर्हि अत्र उदक पर्वत पूरयितव्यवाची नास्ति। मंथोदन सक्तु बिंदु वज्र भार भार हार विवद गायसु च मंथ ओदन सक्तु बिंदु वज्र भार हार विवद गाह इत्येतेषु उत्तरपदेषु उदक शब्दस्य उदकस्य उदित्यम् आदेशो भवति अन्यतरस्याम् उदकेन मंथः उदमंथः उदकमंथः उदकेन ओदनः उदोदनः उदकोदनः उदक मंथा उदकेन ओदन उदोदन उदकोदन सक्तु उदकेन सक्तु उदसक्तु उदक सक्तु उदबिंदु उदक बिंदु उदक वज्र उदवज्र उदक भारम उदभार उदकहार उदहार उदवीवध उदक वीवध उदवाह उदकवाह इत्यमादयः प्रयोगः उदकस्य उदादेशो विकल्पेन भवति। उद अकारांत उद। ओम शांति शांति शांति। ओम श्री गुरुभ्यो नमः। अनुगृहीता स्मः।